श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि श्रीविष्णुचित्तकुलनन्दनकल्पवल्लीं श्रीरङ्गराजहरिचन्दनयोगदृश्याम् साक्षाक्षमां करुणया कमलामिवान्याम् गोदामनन्यशरणः शरणं प्रपद्ये श्रीविष्णुचित्तकुलनन्दनकल्पवल्लीं श्रीरङ्गराजहरिचन्दनयोगदृश्याम् साक्षाक्षमां करुणया कमलामिवान्याम् गोदामनन्यशरणः शरणं प्रपद्ये वैदेशिकश्रुतिगिरामपि भूयसीनाम् वर्णेषु मातिमहिमा नहिमादृशान्ते इत्थं विदन्तमपि मां सहसैव गोदे मौनद्रुहो मुखरयन्ति गुणास्त्वदीयाः त्वत्प्रेयसश्रवणयोरमृतायमानाम् तुल्यां त्वदीयमणिनूपुरसिञ्चितानाम् गोदे त्वमेव जननि त्वदभीष्टवार्हाम् वाचं प्रसन्नमधुरां मम संविधेहि कृष्णान्वयेन दधतीं यमुनानुभावम् तीर्थैर्यदावदवगाह्य सरस्वतीं ते गोदे विकस्वरधिजां भवती कटाक्षात् वाचस्फुरन्ति मकरन्दमुचः कवीनाम् अस्मादृशामपकृतौ चिरदीक्षितानाम् अह्नाय देवि दयत्।